भवती पूजां करोति किमर्थं किमर्थं मातः किमर्थं भवत्याः देवी तु पाषाणखण्डः अस्ति पाषाणखण्डः तर्हि किमर्थं मातः किमर्थं पूजा एवं किमर्थं वदति पुत्र एवं मा वदतु किमर्थं वदति पुत्र किम् अभवत् अस्माकमेतादृशं दुःखं कष्टं तथापि सा देवी भक्तं नैव पश्यति वयं सर्वदा तां वन्दामहे सेवामहे परन्तु सा किं कुर्वन्ति सा केवलं कष्टं यच्छति कष्टं मा पूजयतु मातः मा पूजयतु भवत्याः देवी चक्षुषा काणः अस्ति काणः सा देवी अस्ति सा अवश्यमेव अस्माकं दुःखं मोचयिष्यति हे देवी हे भगवान् भवती तु जानाति मम पुत्र निर्बोधः अस्ति भवती तु जानाति भवत्याः अधिकप्रेम वर्तते मम पुत्रस्य अधिकप्रेमवशादेव वदति हे देवी क्षमां याचे देवी क्षमां याचे मातः भवती इदानीमपि अत्रैव अस्ति किं करोमि मम बहु बुभुक्षा अस्ति किमपि भोजनं ददातु भोजनं तु नास्ति पुत्र गृहे भोजनं तु नास्ति भोजनं नास्ति भोजनं तर्हि किमर्थं मातः किमर्थं वारं प्रस्तरखण्डं पूजयति मातः किमर्थं भवत्याः देवी धनिकानां देवी अस्माकं न भवत्याः देवी दरिद्राणां न मा पूजयतु मातः मा पूजयतु माता कदापि पुत्राय अन्नभावं न यच्छति देव्याः कृते पुष्पं वैल्यपत्रं एतस्य आवश्यकता नास्ति क्षम्यतां हे देवी क्षम्यताम् अहं क्रोधेन पूजायाः स्थालिकां सिक्तवान् भवत्याः क्षम्यतां किं करोमि अहं भवत्याः एतादृशः भक्तः भवत्याः कृते किमपि आनेतुमपि न शक्नोमि भवत्याः कृते प्रसादमपि आनेतुम् असमर्थः कीदृशः भक्तः मम माता अपि गृहे दिनद्वयं यावत् उपवासेन यापयति किं करोमि अहं पुत्रः इति चिन्तनेन घृणः आगच्छति धिक् मां धिक् किं करोमि हे देवी अद्य यदि किमपि उपायं न प्राप्स्यामि तर्हि सत्यं जीवनमेव दास्यामि अहं जीवनमेव त्यजामि जीवनम् पुत्रः भिक्षाटनं कर्तुम् आधीनं
हतवान् बहु। रामदास रामदास हो रामदास रामदास गृहे अस्ति वा? कः अस्ति? किम् इच्छति? कः अस्ति? माता अहं दुर्गादासः अस्मि, रामदासस्य मित्रं। रामदास गृहे अस्ति वा? न पुत्र, रामदासः तु गृहे नास्ति। भवान् किम् इच्छति? मां वदतु। न माता, अहं किमपि न इच्छामि। एतत् रामदासस्य अस्ति। माता कृपया एतत् तस्मै ददातु। एतत् रामदासस्य वा? आम्, रामदासस्य। परन्तु पुत्र, किमस्ति पुत्र? किमस्ति? रक्तं कथमागतं पुत्र? किम् अभवत् भवतः? न माता, एतत् किमपि नास्ति। एतत् किमपि नास्ति। एतत्तु प्रेमवशात् रामदास प्रहारं कृतवान्, परन्तु तत्र कष्टमेव नास्ति। एतत् चिह्नं प्रेम्णः एव, प्रेम्णः एव। अस्तु माता, अहम् आगच्छामि। पुत्र, पुत्र, आगच्छामि। हे देवी, हे भगवान्, किम् अभवत्? कष्टेन दुःखेन मम शान्तः पुत्रः सर्वैः सह विवादं करोति देवी। किं भविष्यति देवी? भवती एव तस्य कष्टं मार्जयतु हे देवी। अहं किं करोमि? अस्माकं कोऽपि नास्ति देवी। अहं किं करोमि देवी? भिक्षाटनं कृत्वा पुत्रः गृहमागच्छति। मातः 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 अरे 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 पुत्र, आगतः। आगच्छतु पुत्र, आगच्छतु। किम् अभवत् पुत्र? मातः अद्यापि किमपि भिक्षां न प्राप्तवान्। मातः अद्यापि किमपि न प्राप्तवान्। कोऽपि भिक्षां न दत्तवान्। किं करोमि अहं? भवत्याः कृते किं ददामि? देव्याः कृते किं निवेदयामि? किं करोमि अहं? किं करोमि? पुत्र, चिन्ता मास्तु पुत्र। पुत्र, अद्यापि भिक्षां न प्राप्तं पुत्र। अद्यापि वयं न खादामः। परन्तु चिन्ता मास्तु पुत्र। देवी अस्ति पुत्र, देवी अस्ति। वयम् अवश्यमेव श्वः खादामः। भविष्यति पुत्र, सर्वं चिन्ता मास्तु पुत्र, देवी अस्ति। कदापि न भविष्यति। कथं मातः? तिष्ठतु, तिष्ठतु। किम् अभवत्? पुत्र, आगच्छतु पुत्र। पश्यतु। किमस्ति मातः? न जाने एतत् किमस्ति, परन्तु भवतः मित्रमस्ति दुर्गादासः। सः आगतवान् प्रातः। सः एव दत्तवान्। पश्यतु किमस्ति। परन्तु पुत्र, भवान् किमर्थं तं प्रहारं कृतवान्? किमर्थम्? एतत् नैव समीचीनं पुत्र। भवान् प्रहारं कृतवान् पुत्र, भवान् प्रहारं कृतवान्। किं वदति मातः? अहं न अवगच्छामि। मम मित्रं? कः मम मित्रं? मम कोऽपि मित्रं नास्ति मातः। किमस्ति? कः मित्रं? मित्रं कः नाम अस्ति? आमां, दुर्गादासः भवतः मित्रं। परन्तु जानाति पुत्र, तस्य मस्तकात् रक्तं वहति स्म। दुर्गादासः भवान् एव प्रहारं कृतवान् पुत्र। रक्तं वहति। अहं प्रहारं कृतवान्। दरिद्र ब्राह्मणस्य मित्रं।
वस्तु पश्यामि ताव पश्यामि किमस्ति सुवर्णानि सुवर्णानि रत्नानि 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 कः दत्तवान् मा कः दत्तवान् स्मरामि पुत्र पुत्र मया सह आगच्छतु शीघ्रं चलतु पुत्र न साधु न माता न बन्धु न दाता न पुत्रो न पुत्री न भृत्यो न भर्ता न जाया न विद्या न वृत्तिर्ममैव गतिस्त्वं त्वमेका भवानि न जानामि दानं न च ध्यानयोगं न जानामि तन्त्रं न च स्तोत्रमन्त्रं न जानामि पूजां न च न्यासयोगं गतिस्त्वं त्वमेका भवानि अनाथो दरिद्रो जरारोगयुक्तो महाक्षीणदीनः सदा जार्यवक्त्रः विपत्तु प्रविष्टः प्रणष्टः सदाहं गतिस्त्वं त्वमेका भवानि गतिस्त्वं त्वमेका भवानि गतिस्त्वं त्वमेका भवानि सत्यं पुत्र पश्यतु पुत्र पश्यतु दिव्याः मस्तके रक्तमस्ति पुत्र यथा दुर्गादासस्य आसीत् पुत्र दुर्गादासः साक्षात् देवी आसीत् पुत्र देवी स्वयम् आसीत् मम स्पर्शे आसीत् पुत्र अहं न अवगतवती पुत्र दुर्गादासः अस्माकं देवी अस्ति पुत्र भवान् किं कृतवान् प्रातः भवान् सालिकां क्षिप्तवान् तेनैव मम देव्याः रक्तं वहति पुत्र मम देवी कष्टम् अनुभवति पुत्र भवान् किं कृतवान् पुत्र भवान् किं कृतवान् किं वदति भवान् मम पुत्र मम देवी किमस्ति वस्त्रखण्डः तदपि रक्तं वहति मम देव्याः प्राणः अस्ति देवी नास्ति हे देवी क्षम्यतां हे देवी क्षम्यतां मम ज्ञानमेव नास्ति अहम् एताभ्यां हस्ताभ्यां किं कृतवान् सत्यं प्रस्तरखण्डः नास्ति भवती साक्षादेव अन्नपूर्णा जनाः सत्यं वदन्ति भवती अन्नपूर्णा भवती दुःखहारिणी कष्टहारिणी क्षमा हे देवी हे मां जगदम्बे हे जगदम्बे भवाब्धावपाये महादुःखभीरु प्रपन्नः प्रकामि प्रलोभि प्रमत्तः कुसंसारपाशबद्ध सदाहं गतिस्त्वं त्वमेका भवानि गतिस्त्वं त्वमेका भवानि गतिस्त्वं त्वमेका भवानि